उत्सवं कृत्वा सखीः आहूय इतर ज्येष्ठान् आहूय तेषां सर्वेषामपि मधुरं ददाति, फलानि ददाति। एषा लता पुष्पवती अभवत्, एषा लता पुष्पवती अभवत् इति उत्सवं करोति। अतः एतादृश उत्तम दाम्पत्य भावि दाम्पत्य धर्म शिक्षणं सा प्राप्तवती शकुन्तला। आद्येव कुसुम प्रसूति समये यस्याभवत्युत्सवः सेयं याति शकुन्तला पतिगृहं। सा इयं शकुन्तला पतिगृहं याति सर्वैरनुज्ञायताम्। अनन्तरम् इदानीं शकुन्तलां साक्षात् गृहीत्वा कण्वः उपदिशति, गृहस्थधर्मान् सर्वान् उपदिशति। विवाहानन्तरं गृहस्थधर्मस्य बोधनेन लाभो नास्ति। विवाहात् पूर्वमेव गृहस्थधर्माणां बोधनं कर्तव्यम्। बालिकानां कृते वा बालकानां कृते वा वयं विवाह अनुकूलता बुद्धिर्यथा भवति तथा प्रेरणं कर्तव्यम्। अत एव शकुन्तलां प्रति वदति, हे वत्से इदानीं त्वं शासनीया असि, अतः त्वमिदानीं मया शासनीया असि। शुश्रूषस्व गुरून्। पतिगृह प्राप्ति अनन्तरं शुश्रूषस्व गुरून्। गुरवः इत्युक्ते श्वशुरः श्वश्रूः तदपेक्षया ज्येष्ठाः ये सन्ति तान् गुरून् सर्वान् अपि शुश्रूषस्व सेवस्व। केवलं भर्तृसेवा एव प्रधाना न, मातापितृवत् श्वश्रूश्वशुरसेवापि मुख्या। शुश्रूषस्व गुरून् कुरु प्रियसखी वृत्तिं सपत्ने जने। सपत्नः जनः इत्युक्ते वयं तेलुगु भाषायां तोडिकोडल्लु इति वदामः तत्। अतः ये सहस्नुषाः भवन्ति ताः सहस्नुषाः याः सन्ति तासु सखी बुद्धिं कुरु, सुहृद्बुद्धिं कुरु, शत्रुबुद्धिं न कुरु। अग्रजयोः भार्ये शत्रुबुद्धिं कृत्वा अग्रजयोः अनुजयोः विभागं कुर्वन्ति। अतः तथा भवति। पतिपक्षपातेन पतिसोदरपत्नीनां विवादं कृत्वा पतिसोदरांश्च दूरे न करोतु। सर्वान् कुटुम्बे एकताभावे स्थापयतु। शुश्रूषस्व गुरून् कुरु प्रियसखी वृत्तिं सपत्नी जने। पञ्चनिमेषकेषु पूरयिष्यामि। भर्तुर्विप्रकृतापि रोषणतया मास्म प्रतीपङ्गमः। भर्ता कदाचित् कोपं कुर्यात्, तथापि भर्तुर्विप्रकृतापि रोषणतया मास्म प्रतीपङ्गमः। भर्ता कुपितवान् इति कृत्वा अहमपि कुप्यामि इति कोपं न दर्शयतु वत्से। अतः भर्तुर्विप्रकृतापि रोषणतया मास्म प्रतीपङ्गमः। भूयिष्ठं भव दक्षिणा परिजने। परिजनाः सेवकाः ये भवन्ति तेषु सेवकबुद्धिं न करोतु। दाक्षिण्यबुद्धिं कृत्वा सोदरबुद्धिं बन्धुबुद्धिं कृत्वा अन्नादिकं ददातु सेवकानां कृते। एते कर्मकराः इति मम सख्यः मम साहाय्यं कुर्वन्ति इति आलोचनं करोतु। अतः भूयिष्ठं भव दक्षिणा परिजने भाग्येषु अनुत्सेकिनी। उत्सेकः नाम गर्वः। गर्वः कदापि न भवेत् स्त्रियः। ऐश्वर्ये सत्यपि गर्वः न भवतु, ऐश्वर्यं नास्ति चेदपि गर्वः न भवतु। भाग्येषु अनुत्सेकिनी यान्त्येवं गृहिणी पदं युवतयः। एवं युवतयः उत्तमाः गृहिणी पदं प्राप्नुवन्ति।